काञ्चनपद्धतिः द्वाविंशी। कल्याणप्रकृतिं वन्दे भजन्तीं काञ्चनश्रियं पदार्हां पादुकां शौरेः पद एव निवेशितां कल्याणप्रकृतिं वन्दे भजन्तीं काञ्चनश्रियं पदार्हां पादुकां शौरेः पद एव निवेशितां मधुजित्तनुकान्तितस्कराणां जलदानामभयं विधातु कामा चपलेव तदङ्घ्रिमाश्रयन्ती भवती काञ्चनपादुके विभाति। निकषीकृतरम्यकृष्णरत्ना भवती काञ्चनसम्पदं व्यनक्ति परिपुष्यति पादुके यदीक्षा सहसा नः समलोष्टकाञ्चनत्वम्। सुरभिर्निगमैः समग्रकामा कनकोत्कर्षवती पदावनित्वं दिशसि प्रतिपन्नमाधवश्रीः अनिशोन्निद्रमशोकवैभवं नः। सतिवर्णगुणे सुवर्णजातेः जगति ख्यातमसौरभादवर्णं श्रुतिसौरभशालिना स्वहेम्ना भवती शौरिपदावनियुधास्तत्। प्रतिपन्नमयूरकण्ठदाम्ना परिशुद्धेन पदावनिस्वकेन कमलास्तनभूषणोचितं तत् भवती रत्नमलङ्करोति हेम्ना। कान्त्यापरं पुरुषमाप्रणखात् सुवर्णं कर्तुं क्षमा त्वमसि काञ्चनपादरक्षे अन्यादृशीं दिशसि या विनतस्य दूरात् आरग्वदस्तबकसम्पदमिन्दुमौळेः। चन्द्राकृतिः कथमकल्पयथास्तदानीं वैमानिकप्रणयिनी वदनाम्बुजानां विक्रान्तिकालविततेन निजेन धाम्ना बालातपं बलिविमर्दनपादुके त्वं लेभे तदा प्रभृति नूनमियं भवत्याः कान्त्या कवेरतनया कनकापगात्वं यावन्मुकुन्दपदहेमपदावनित्वं पुण्यं विभूषितवती पुलिनं तदीयम्। चित्रं सरोजनिलया सहितस्य शौरेः वासोचितानि चरणावनिसंविधित्सोः सद्यो विकासमुपयान्ति समाधिभाजां चन्द्रातपेन तव मानसपङ्कजानि। त्वय्येव पादमधिरोप्य नवं प्रवाहं नाथे पदावनि निशामयितुं प्रवृत्ते आत्मीयकाञ्चनरुचा भवती विधत्ते हेमारविन्दभरितामिव हेमसिन्धुम्। विहरति पुलिनेषु त्वत्सखे रङ्गनाथे कनकसरिदियं ते पादुके हेमधाम्ना वहति सलिलकेळीस्रस्तचोळावरोध स्तनकलशहरिद्रा पङ्कपिङ्गामवस्थाम्। सुरभिनिगमगन्धा सौम्यपद्माकरस्था कनककमलिनीव प्रेक्ष्यसे पादुके त्वं भ्रमरैव सदा त्वां प्राप्तनानाविहारः शतमखमणिनीलः सेवते शार्ङ्गधन्वा। कनकरुचिरवर्णां पादुके सह्यसिन्धुः श्रियमिव महनीयां सिन्धुराजस्य पत्नी स्वयमिह सविधस्था सौम्यजामातृयुक्ताम् उपचरति रसेन त्वामपत्याभिमानात्। अनुकलमुपजीव्या दृश्यसे निर्जराणां त्रिपुरमथनमौळौ शेखरत्वं दधासि। प्रतिपदमधिगम्य प्राप्तशृङ्गासि शौरेः तदपि चरणरक्षे पूर्णचन्द्राकृतिस्त्वं। कनकमपि तृणं ये मन्वते वीतरागाः तृणमपि कनकं ते जानते त्वत्प्रकाशैः। मधुरिपुपदरक्षे यत्पदर्थोपनीतान् परिणमयसि हैमान् देवि दूर्वाङ्कुरादीन्। विशुद्धिमधिगच्छति ज्वलनसङ्गमात् काञ्चनं विदन्ति च जगन्ति तन्न खलु तद्विपर्यस्यति। कथं कनकपादुके कमललोचने साक्षिणी त्वयैव परिशुद्धता हुतभुजोऽपि जाघट्यते। तारासङ्गप्रथितविभवां चारुजाम्बूनदाभां त्वामारूढस्त्रिदशमहितां पादुके रङ्गनाथः। सञ्चारिण्यां सुरशिखरिणस्तस्थुषा मेखलायां धत्ते मत्तद्विरतपतिना साम्यकक्ष्यां समीक्ष्यां। कनकरुचिरा काव्याख्याता शनैश्चरणोचिता श्रुतगुरुबुधा भास्वद्रूपा द्विजाधिपसेविता। विहितविभवा नित्यं विष्णोः पदे मणिपादुके त्वमसि महती विश्वेषां नः शुभाग्रहमण्डली। कनकरुचिरा काव्याख्याता शनैश्चरणोचिता श्रुतगुरुबुधा भास्वद्रूपा द्विजाधिपसेविता। विहितविभवा नित्यं विष्णोः पदे मणिपादुके त्वमसि महती विश्वेषां नः शुभाग्रहमण्डली। प्रज्वलितपञ्चहेतिः हिरण्मयीं त्वां हिरण्यविलयार्हः आवहतु जातवेदाः श्रियमिव नः पादुके नित्यं। प्रज्वलितपञ्चहेतिः हिरण्मयीं त्वां हिरण्यविलयार्हः आवहतु जातवेदाः श्रियमिव नः पादुके नित्यम्। इति श्रीपादुकासहस्रे काञ्चनपद्धतिः द्वाविंशी।